यजन्तः सदमाद्देशो अजग्गस्यामुपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु पातप्राणेतमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावतिर्यज्ञया पुनयितु मां बृहस्पतिर्चष्टभिः वरिचष्टैर्देवमन्विभिः अग्ने कृत्वा अपुनेहि मा तेन देवा अपुनात तेनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनेमहे यस्मे भद्रे रद्येते ऋषभिः सम्भतो रथं सर्वकं सम्पुनति सुरितप्पादुनस्य नाम पावमाने रुद्येते ऋषभिः सम्भृतो रथं तस्मै सरस्वते दुहे क्षीरकं सर्पिर्मदोगमं पावमाने स्वस्तयनेः सुदुघायुतदस्तः ऋतुभिः सम्भृतो रथः ब्राह्मणे समुदकं हृतं पावमाने सनन्तनः इमं लोकमुदागमं कामान् समर्दयन्तुनः देवी देवी समावृताः पावमाने स्वस्तयनेः सुदुघायुतस्ततः ऋषभिः सम्भृतो रथः ब्राह्मणे समुदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यं पुनन्तु मां प्राजापत्यं पवित्रं ततोऽध्यातं हिरण्मयं तेन ब्रह्मवितो वयं भूतं ब्रह्म पुनेमहे इन्द्रश्च एवे सगमा पुनातु सोमश्च वरुणश्च मेत्या यमो राजा प्रमृडा पुनातु मा जातवेदा मूर्छयन्त्या पुनातु तत्संयोरावृणेमहे गातं यज्ञाय गातं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातवेषजं सन्नो अस्तद्धिपते संचतुष्पदे ॐ शान्तिः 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 यज्ञपादावेकृतं पाताजोतो यो अभिरक्षादत्तनः प्रजाप्रोकोशपुरुषा विराजते उदत्यं जातवेदसं देवं वाहन्ति केतवाः उदे विश्वाय सूर्यं येनापावकजक्षास पुरण्यं दञ्जनामनो संवारुणपश्याते देव्याः अध्वर्यो आगातज्ञरथेन सूर्यत्वजा मध्वा यज्ञग्रसमं जाते तं रत्नधायं वेणश्चोदयच्चित्रं देवानाम् आनहिलाभिर्विदधे तत्तविश्वानारस्तविता देवयेतो अपि यथा युवानो मच्छादानो विश्वं जगातपिपित्वेमानेषा यदत्तगच्छावित्रकन्धकाभिसूर्या सर्वं तदिन्द्रदेवते धरनिर्विश्वधर ततो ज्योतिष्कृतादिसूर्या विश्वमाभाधिरोचनं तत्सूर्यस्य देवत्वं तन्माहित्वं मध्यागतोर्विदातज्ञसञ्जाभार यदेतयुक्तहरितस्वदत्तादाद्रात्रिवादस्तनुते किमस्मै तन्मित्रस्य वरो न चाभिदक्षे सूर्योरूपं गणतेद्योरुपस्ते अनन्तमन्यद्रदादस्य वादकष्टमन्यद्धरितः सम्भारन्ते मन्महादिसूर्यबलादित्यमहादि महस्ते ततो माहिमापानस्य ते अध्यादेव महादि तत्सूर्यस्ववास महादिसप्रादेव महादि अन्नादेवानामधुर्यपुरोहितोपज्यजनदाभ्यं राजन्दैव सूर्यं विश्वेदन्द्रस्य भक्षता तसोर्जातेदनामानपोजसा प्रतिभागं नदेदिमा अद्यादेवावदेता सूर्यस्य निरग्गादप्रभृता निरावज्यात् तन्नो मित्रो वरो नो मामहन्तामदे दश्यन्तपृथिवेव तद्योः आकष्टेन रजसा वर्तमानो निवेदयन्नमतं मर्त्यञ्ज हिरण्यजेन तपितारथेन देवो यादिभुवनानि पश्यन् समास्त्वाग्निर्तवो वर्धयन्ति संवत्सरार्षायो यानि सत्या सन्दिव्येनादिधिरोचनेन विश्वाभाहि प्रतिदत्ततस्सः सञ्जयन्दस्वाग्ने प्रजाबोधयैरमुच्चादिष्टमहते सौभागाय
माचारिरदपदत्तादे अग्ने ब्रह्माणस्ते रसन्दमान्ये स्वामग्ने वृणदे ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः सपत्नानो अभिमाददित्यस्व गजदाहत्यप्रायच्छन् इहैवाग्ने अधेदारया रजं मात्वा निग्रहं पौरवजतो निकारिणः क्षत्रमग्ने सुयममत्तदुभ्यापदत्ता वर्धतान्ते अनर्थतः क्षत्रेण अग्ने स्वायत्सङ्करावस्वमित्रेण अग्ने मित्रधेयतस्व सजातानां मध्यमस्थाय धिराज्ञामग्ने विहव्यो दिदिः अतिनिहो अतिश्रद्धो जजत्यमत्यरातिमग्ने विश्वाख्यग्ने दुरितादगद्वातास्तम्भ्यग्सकवेरग्रयन्दाः अनादृश्यो जातवेधा अनक्षता विरालग्ने क्षत्रवृद्धिः विश्वासा अप्रमञ्जन्मानोषेर्भयस्तिवाभिरद्यपरे पाहिनो हृदे बृहस्पते तवितर्पोदयेनङ्गसग्गसेतं जिच्छन्तराङ्गसग्गशेषाधि वर्धयेन महते सौभागाय विश्वाय नमनो मतन्तु देवाः अमुत्रभूयादयद्यमद्य बृहस्पते अभिधस्तेरमुञ्चः प्रत्योगतामच्चिरामृत्युमस्माद्देवानामग्ने विषजादतेभिः उज्जयन्तमादत्तरित्वपश्यन्त उत्तरं देवं देवत्रासूर्यमगन्मज्योतिरुत्तमाम् आनो भद्रात्कता भोजन्त विश्वतदब्दासो अपारेदास बुद्धिताः देवानो यथा सतमिद्वृध असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मतर्रोजो यतां देवानाग्राजरभिनो निवर्ततां देवानाग्रसख्यमुपादेति मा वयं देवानायप्रतिरन्तु जीवसे तान् पूर्वाजान् विदाहो महे वयं भगं मित्रमदेतिं दक्षमश्रधम् अर्यमणं वरोणङ्गसोमामच्चिरादरस्वतेरस्सुभगामयस्करते तन्नो वातो मयो भुवादवेरजं तन्माता पृथिवे तत्पिता द्यौः तद्ग्रावानश्चोमसुतो मयो भुवत्तदश्विनासुरतं दृष्ट्या युवं तमीशानं जगातत्तत्तुषस्पतिं धियञ्जन्नमवदे उमहे वयं पूषानो यथा वेदासामसद्रथे रक्षिता पायुरदब्जस्वस्तये स्वस्ति न इन्द्रो वृद्धस्रावा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधात वृषादश्चामृतप्रस्ते मातरस्सुभं यावानो विदधेषु जग्मायः अग्निजग्वामनावशूरादक्षतो विश्वेनो देवावतागामन्यः भद्रं कर्णे विष्णुयाम देवा भद्रं पश्येमाक्षभृजत्राः स्थिरैरङ्गैः सुष्ठवाग्गहस्तनोभिर्व्यासेम देवहेतं यदायोः उदमिन्न शरदो अन्ते देवायत्राणचक्राजरसं तनूनां पुत्रासो यत्रा पितरो भवन्ति मानो मद्यारेर्षतायर्गन्ताः अदेदद्यौरदेदरन्तरिक्षमदेदरमातादपितादपुत्रः श्वेदेवा अदेदपञ्चजना अदेदर्जातमदेदज्जनित्तां नमस्ते रुद्रमन्यवावतो दैषावे नमः बाहुभ्यामुदते नमः या ते रुद्रशिवा तनो रघोरापापगादिनि तया नस्तन्वा सन्दामजागरे सन्दापिजाकसेः यामिषं गिरिसन्तहस्ते बिभर्षस्तावे शिवाङ्गिरित्रताङ्कुरुमाहिग्गसे पुरुषं जगाते शिवेन वजातात्मागरिताच्छावदामते यथा नत्तर्वमिञ्जहाद यक्ष्मङ्गसुमनाजाते अध्यावोचतदेवत्ता प्राथमो दैव्याभिषग अहे अग्गतसर्वान् जम्भयान् सर्वात्तया ददा ज्ञादराजे परादुव असौयत्ताम्रो आरुणवतपभ्रष्टमङ्गलाः एते रङ्गरुद्राभितादृष्टतागत्रतवेषा गलायेमहे असव्यामदर्पादनेरग्रेवो विलोहितः
तैरं गोपादसन्नदसन्नुदहार्यसधर्षमणयादिनः नमोत्तरग्रेवादस्राष्ट्राय मेरुष अतो जयत्तसुत्तानो हन्तेभ्यः करन्नमः प्रपञ्चदन्वानस्तमभयोरात्र्योद्यां याच्चतयस्तैषावपराधभागवप विद्यन्तरङ्कवर्तिनो विसर्योभाणभावुत अनेसन्नत्तयायुषावपुरस्तनिषङ्गतः परेते धन्वानो हेतिरत्वां व्रेणत्वविश्वदाः अदयेषुधिस्तवरेस्पन्नदेहितं याते हेतिर्मेष्टमहस्ते बभूवते धनोः तयात्मान् विश्वदत्तमायत्मजापरे भुज अवदत्तधनष्टग्रदगत्राड्डसदेषुधे धीर्याधल्यानां मुखादिवोरस्सुमना भव नमस्तायोधाय नादाय दृष्टवे भाभ्यामुदते नमो बाहुभ्यान्तवधन्वाणे मानो महान्तमुदमानो अर्भकं मानवक्षन्तमुदमानावक्षितं मानो वदे पितरं मोदमातरं प्रियमानस्तन्वो रुद्धरेरिरः मानस्तोकेतनाय मानायोषिमानो गोषुमानो अश्वेदुरेरिरः मानो वीरान् रुद्रभाविनो वधेर्हविष्मन्दसदमित्रा अवामहे नमो हिरण्यभागवेदेनान्यदिदाञ्जपताये नमो नमो वृक्षेभ्यो हरेकेतेभ्यः पदूनां पताये नमः नमः षष्पिञ्जराजतृषे मते पतेनां पताये नमो नमो हरेकेतायोपवीशना वृक्षाणां पताये नमः नमो बभ्रजायां व्याधिनां पताये नमो नमो भवस्याहेत्ते जगातां पताये नमः नमो रुद्राय तदाय नक्षत्राणां पताये नमो नमः सूतायाहन्ते वनानां पताये नमः नमो रोहिताय स्वपताय वृक्षाणां पताये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पताये नमः नमो मन्त्रिणाय वानजाय कक्षाणां पताये नमो नमः उच्छैर्घोषाय वृन्दयाते पत्तीनां पताये नमः नमः कृष्णाय ताजधापते सत्तानां पताये नमो नमः सहामानायनं व्याधिनेनां पताये नमः नमः ककुभाय शङ्करास्तेराणां पताये नमो नमो निजरवे परजरायारण्याणां पताये नमः नमो वञ्जते परिवञ्जते स्तायूनां पताये नमो नमो निशङ्किरा इषितिमते तस्काराणां पताये नमः नमः श्रुकायुभोजगाग्रदज्जोविष्टतां पताये नमो नमो शिवद्धो रत्नं जरद्धो विकृन्तानां पताये नमः नमः उष्टेषणागरधराज कुलुञ्चानां पताये नमो नमः इषबन्धो धन्वायुभ्यश्चवो नमः नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयच्छद्भ्योश्चवो नमः नमो वेदद्भ्यो विद्यद्भ्यश्चवो नमो नमः शपद्भ्यो जाग्रद्भ्यश्चवो नमः नमः शयानेभ्यः आसीनेभ्यश्चवो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्चवो नमः नमः सभापतिभ्यश्चवो नमो नमः स्वेभ्यो स्वापतिभ्यश्चवो नमः नमो व्याधिनेभ्यो विद्यन्तेभ्यश्चवो नमो नमः उगानां भद्रग्रहतेभ्यश्चवो नमः नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमः राधेभ्यो राधापतिभ्यश्चवो नमः नमो ऋक्षेभ्यो ऋक्षापतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमः नमः सेनाभ्यश्चवो नमो नमो रथेभ्यो रथेभ्यश्चवो नमः नमः क्षत्रेभ्यः सङ्ग्रहेतृभ्यश्चवो नमो नमो महद्भ्यो अर्धकेभ्यश्चवो नमः नमः तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलारेभ्यः कर्मारेभ्यश्चवो नमः नमो निषादेभ्यः पञ्चष्ठेभ्यश्चवो नमो नमः स्तनिभ्यो मृगजभ्यश्चवो नमः नमः चभ्यश्चवादिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः स्वपवाय च वसुपताय च नमो नीलग्रीवाय सुतिकण्ठाय च नमः कवर्धनाय च वित्तकेताय च नमः सकस्राक्षाय च ततधन्वने च
नमो गिरिधयाय जपविट्टाय नमो मेलट्टमाय च सोमतेज नमो ह्रस्वाय जवामनाय नमो मृगते जवर्षे जतेज नमो वृद्धाय जवर्धे नमोऽघ्र्याय च प्रथमाय च नमो आसवे जराय नमः शीघ्राय च सेभ्याय च नम ऊर्म्याय च वत्कन्याय च नमो नादेजाय तद्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पौर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः वुर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आजुषेनाय च सुरादाय च नमः शूराय च वपेधिनाय च नमो बिल्मिनाय च कवचनाय च नमो वर्मिणाय च वरोधिनाय च नमः श्रुताय च श्रुतसेनाय च नमो दन्तभ्याय च हन्याय च नमो दिष्टवाय च प्रभृताय च नमो निषङ्गनाय च धृतिमताय च नमस्तेष्णाय च युधनाय च नमस्तायुधाय च तदन्वानाय च नमः श्रुत्याय च वत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च रज्याय च नमो नादेयाय च वैसन्ताय च नमः कौप्याय च वट्याय च नमः ईध्र्याय च दप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वाद्याय च वैष्ण्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः सङ्गवाय च पशुपताय च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो अन्ध्रेधानेय च नमो वृक्षेभ्यो हरिकेतेभ्यो नमः ताराय नमः सम्भवे च मजोभवे च नमः सङ्कराय च मयस्कराय च नमः शिवाय शिवताराय च नमः भार्याय च भार्याय च नमः प्रतरानाय चोत्तरानाय च नमस्तेथ्याय च कूल्याय च नमः षष्ट्याय च पैण्याय च नमः श्रीगद्याय च प्रभाग्याय च नमः किग्गाजलाय च क्षयनाय च नमः कवर्धनाय च पुलस्त्याय च नमः हिरण्याय च प्रबध्याय च नमो वृद्ध्याय च गोट्याय च नमः स्थल्भ्याय च गाट्याय च नमो हृद्याय च नभेष्ट्याय च नमः काट्याय च कक्वरेट्टाय च नमः शुच्याय च हरिद्याय च नमः पाङ्गभ्याय च रजस्याय च नमो लोप्याय च लोप्याय च नमो ऊर्व्याय च शूर्व्याय च नमः पर्णाय च पर्णसुधाय च नमः वधुरमाणाय च विघ्नते च नमः आख्यतते च प्रख्यतते च नमः जगद्धातुनट्टम्बो नमः नमो वक्रकेभ्यो देवानाङ्गहृदयेभ्यो नमो विजन्मत्तेभ्यो नमो विक्षणत्तेभ्यो नमः अनर्हतेभ्यः त्रयभयन्तत्पथे दरिद्रणैलालोकिता आसां प्रजानामेषां पशूनां माभेर्मोरं मोचानः किञ्चन मामते इमा रुद्राय तपसे कवर्धनक्षयद्वेराय प्रपारामहे मतेः यथा समसद्विजचतुष्पथे विश्वं विष्टं ग्रामे अस्मिन्नानातुरां या ते रुद्रशिवा तनोऽस्तिवा विद्वा भेषजे शिवरथस्य भेषजे दया नो मुलजीवते हरिणो हेते रुद्रस्य वृद्ध्यात्परद्वेषस्य दुर्मतर्महेगात् अवश्चरमगवद्वत्तनट्टमेड्वस्तोकायतनाजाजमल मेलट्टमधिवादमधिवोनस्तुमना भव परमे वक्षायोधं निधाय कृत्यं वसानादरपिनाकं बिभ्रदागाहि के रुद्रपिलोयुध नमस्ते अस्तु भगवः यास्ते सकस्रज्ञहेतयोऽन्यमस्कन्निपापन्तु ताः सहस्रान् सहस्रतो भाग्योस्तवा हेतयाः तासामीशानो भगवत्पराधीनामुखागति असङ्ख्यातसहस्रान् ये रुद्रादिभूम्याम् तेषोऽद्वैतयोजने वदन्वादन्मदे अस्मिन्माद्यार्णवेन्दरिक्षे भवाधि तेषाद्वैतयोजने वदन्वादन्मदे
नीलग्रीवादिकण्डादिवग्रुद्रापस्कृताः तेषाङ्गदगट्टयोजने वदन्वादन्मदे नीलग्रीवादिकण्डाः सर्वाधक्षामाचराः तेषाङ्गदगट्टयोजने वदन्वादन्मदे ये विट्टेषुष्पञ्जराणीलग्रीवाविलोहिताः तेषाङ्गदगट्टयोजने वदन्वादन्मदे ये भूतानामदेवतया विधिकादक्कवर्धिनाः तेषाङ्गदगट्टयोजने वदन्वादन्मदे येतावन्दच्च भूजाङ्गददशो रुद्रावेदद्धिर तेषाङ्गदगट्टयोजने वदन्वादन्मदे अमोतरुद्रेभ्यो ये दिविजेषां वरिषमिरावः तेभ्यो दशप्राचेर्ददा दक्षिणा ददप्रदेशेर्ददो देशेर्दशोर्ध्वाः तेभ्यो नमोऽस्तुते नामलयन्तते नामन्तो तेजं दृष्ट्वा इत्यानोद्वेणुतमेषा जम्भेदद्मः अमोतरुद्रेभ्यो येन्दरिक्षेषां वदैरवः तेभ्यो दशप्राचेर्ददा दक्षिणा ददप्रदेशेर्ददो देशेर्दशोर्ध्वाः तेभ्यो नमोऽस्तुते नामलयन्तते नामन्तो तेजं दृष्ट्वा इत्यानोद्वेणुतमेषा जम्भेदद्मः मग्गस्तरमोज्जस्सन्तं दयापां प्रपेणमग्नेशरस्य मध्ये उत्सं तदधारपर्वन् समुद्रयज्ञ सदा नमावेदस्व गतं मे मुक्षे गतमच्चयो निर्गतत्सतो गतं वस्य धाम अनुश्वधमावगमादयस्व स्वाहा गतं वृषभवक्षे हव्यं समुद्रादोर्मिर्मदो मा उदारुदपाङ्गसुनासमामदत्तमानटे यदच्चनामगुग्गं यदत्ते जिह्वा देवानामदच्चनाभेः वजन्नाम प्रभ्रावामागदच्चात्मयज्ञदारयामा नमोभिः बब्रह्मा श्रेणवच्छस्य मानन्ददशृङ्गोपमेन् गौरयतद् सत्ता शृङ्गात्रयोच्चपादाद्यैर्दप्तोत्तादोऽस्य तदा आबद्धो वृषभोरोरवेद महादेवो मत्याौ आविवेश तदा आहितं परभिर्गुग्यमानङ्गवेदेवासो गतमन्वविन्दन् इन्द्र एकं गतोर्येकं जजानवेनादेकग्रस्वधया निष्ठादक्षोः एताहरन्दरुद्ध्याः समुद्रा चतौराजा रिपुनानावचक्षे विदश्च धाराः समिधो रसन्तदा जोषानो अर्यत जातवेदाः कन्या आयुवहतु मे तवावो अञ्जञ्जानाभिजाकसेमि यत्र सोमन्सोजते यत्र यज्ञो गतस्तदाराभितत्पावन्ते अभ्यश्रुतिं गव्यामाजमस्तादो भद्राद्रवेणानुदत्ता त्वं यज्ञन्नाय तदेवतानो गतश्चदारामधो मत्पवन्ते धामन्ते विश्वं भुवानमदशतमन्तस्यामद्ररुद्धन्तराजोषे अपामने केशमिथेयाभृतत्तमस्यां मजोबन्धन्तोर्मिं वाजश्च मे प्रथवच्च मे प्रयादिश्च मे प्रदेदिश्च मे झेतिश्च मे कदश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे सुतिश्च मे ज्योतिश्च मे स्वश्च मे ज्ञेनाकल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे शोच मे चित्तं च माधीतं च मे वाक् मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ज्ञेनाकल्पन्तां ओजश्च मे सकश्च मे आत्मा च मे तनोश्च मे शर्मा च मे वर्मा च मे अङ्गान च मे स्थेर च मे परो अग्र च मे शरीरान च मे आयुश्च मे जरा च मे ज्ञेनाकल्पन्तां ज्येष्ठं च मे आधेपत्यं च मे मन्यश्च मे भामश्च मे अमश्च मे अम्बश्च मे देमा च मे महिमा च मे परिमा च मे प्रथिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे ज्ञेनाकल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे मगश्च मे कैला च मे मोदश्च मे जातं च मे जनित्यमानं च मे सूक्तं च मे सुगतं च मे ज्ञेनाकल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुबद्धं च मरुद्धं च मरुद्धिश्च मे क्लद्धं च मे क्लद्धिश्च मे मदच्च मे सुमदच्च मे ज्ञेनाकल्पन्तां यन्ता च मे धत्ता च मे क्षेमश्च मे अतिथिश्च मे विश्वं च मे मगश्च
मे संविच्चा मे ज्ञात्रञ्च मे श्रीरञ्च मे अलयश्च मे सोच्चा मे प्रदोच्चा मे ज्ञानाकल्पन्तां सञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनदश्च मे भगश्च मे द्रवेरञ्च मे भद्रञ्च मे चेत् मे वदेत् मे दत्त मे ज्ञानाकल्पन्ताम् ऊर्चा मे सुहृदाद मे पयश्च मे रथश्च मे घृतञ्च मे मधोज मे सद्यश्च मे तपेदश्च मे विषश्च मे विष्टिश्च मे जयत्रञ्च मोद्भित्यञ्च मे यज्ञेनाकल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भायञ्च मे सुगञ्च मे दयानञ्च मे दूषाश्च मे सुधिरञ्च मे यज्ञेनाकल्पन्ताम् रजश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुजा मे प्रभुजा मे पूर्णञ्च मे पूर्णतारञ्च मे पूजावञ्च मे क्षितञ्च मे अन्नञ्च मे चक्ष मे ज्ञानाकल्पन्ताम् व्रीहयश्च मे जवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे प्रियङ्गावश्च मे नावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मधुराश्च मे ज्ञानाकल्पन्ताम् अस्माच मे मृत्तिकाच मे गरजश्च मे पर्वताश्च मे शिकादाश्च मे वनस्पताश्च मे हिरण्यञ्च मे यश्च मे शीतञ्च मे द्रवश्च मे श्यामञ्च मे लोहञ्च मे ज्ञानाकल्पन्ताम् अग्नश्च महापश्च मे विरुदश्च मवोषादयश्च मे कट्कपत्याश्च मे कट्कपत्याश्च मे ग्राम्याश्च मे पदवारण्याश्च मे वित्तञ्च मे वित्तश्च मे भूतञ्च मे भूतश्च मे ज्ञानाकल्पन्ताम् वसोच मे वसतश्च मे कर्माच मे दत्तश्च मे आर्तश्च मे यामश्च मे इत्याच मे गतश्च मे ज्ञानाकल्पन्ताम् अग्नश्च मयेन्द्रश्च मे सोमश्च मयेन्द्रश्च मे सविता च मयेन्द्रश्च मे सरस्वती च मयेन्द्रश्च मे पूषा च मयेन्द्रश्च मे बृहस्पतिश्च मयेन्द्रश्च मे ज्ञानाकल्पन्ताम् मित्रश्च मयेन्द्रश्च मे वरुणश्च मयेन्द्रश्च मे धाता च मयेन्द्रश्च मे त्वष्टा च मयेन्द्रश्च मे मरुतश्च मयेन्द्रश्च मे विश्वदेवे देवायेन्द्रश्च मे ज्ञानाकल्पन्ताम् पृथिवी च मयेन्द्रश्च मे अन्तरिक्षञ्च मयेन्द्रश्च मे यौश्च मयेन्द्रश्च मे समाश्च मयेन्द्रश्च मे नक्षत्राणि च मयेन्द्रश्च मे यश्च मयेन्द्रश्च मे ज्ञानाकल्पन्ताम् अग्गादश्च मे रज्जुश्च मे धाम्बश्च मे देवतश्च मे उपाग्रदश्च मे अन्तर्यामश्च मयेन्द्रवायवश्च मे महेश्वरुणश्च मे अर्जुनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्रे च मे ज्ञानाकल्पन्ताम् आघ्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्तेजाश्च मे अनुष्कैवल्यश्च मे सावित्रश्च मे दारस्वतश्च मे पात्रे मदश्च मे आर्योधनश्च मे ज्ञानाकल्पन्ताम् उदश्च मे समदाश्च मे वायव्याश्च मे ध्रोणकलशश्च मे राभाश्च मे दुषवाणश्च मे बोधभृश्च माधवनयश्च मे वेदश्च मे भरगश्च मे सुगाकारश्च मे वृतश्च मे ज्ञानाकल्पन्ताम् अग्नश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे सुमेधश्च मे पृथिवी च मे तेजश्च मे यश्च मे ज्योश्च मे इङ्गलायश्चक्वारोधश्च मे ज्ञानाकल्पन्ताम् व्रतञ्च मृतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे वोरवट्टे मे बृहस्रतन्त्रे च मे ज्ञानाकल्पन्ताम् एकाच मे तिस्रश्च मे तिस्रश्च मे पञ्चाच मे पञ्चाच मे सप्तच मे सप्तच मे नवाच मे नवाच मयेकादश च मयेकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चादश च मे पञ्चादश च मे सप्तदाश च मे सप्तदाश च मे नवादश च मे नवादश च मयेकाविद्यादश च मयेकाविद्यादश च मे त्रयोविद्यादश च मे त्रयोविद्यादश च मे पञ्चाविद्यादश च मे पञ्चाविद्यादश च मे सप्तविद्यादश च मे सप्तविद्यादश च मे नवाविद्यादश च मे नवाविद्यादश च मे एकत्रज्ञादश्च मे एकत्रज्ञादश्च मे त्रयत्रज्ञादश्च मे ज्ञानाकल्पन्ताम् तदस्रश्च मे अष्टौ च मे अष्टौ च मे द्वादश मे द्वादश मे सोलादश मे सोलादश मे विद्यादश्च मे विद्यादश्च मे चतुर्विद्यादश्च मे चतुर्विद्यादश्च मे अष्टाविद्यादश्च मे अष्टाविद्यादश्च मे द्वात्रज्ञादश्च मे द्वात्रज्ञादश्च मे षट्त्रज्ञादश्च मे षट्त्रज्ञादश्च मे चत्वारिज्ञादश्च मे चत्वारिज्ञादश्च मे
चतुश्चत्वारिगतमे चतुश्चत्वारिगतमेट्टाचत्वारिगतमे कल्पन्तां प्रविश्च मे द्रवेद मे दित्यवाच मे दित्योहेद मे पञ्चाविच्च मे पञ्चावेद मे त्रिवच्च मे त्रिवच्च मे व्यावाच मे दुर्योहेद मे कल्पन्तां अष्टवाच मे वट्टौहेद मक्कद मे वदद मे ऋषवच्च मे वेगच्च मे नट्वाङ्गच्च मे धेनुच्च मे कल्पन्तां राजाय स्वाहा प्रथमाय स्वाहा विजयाय स्वाहा कदावे स्वाहा अदावे स्वाहा पदाय स्वाहा अन्ने मुद्दाय स्वाहा मुद्दाय वैनङ्गधराय स्वाहा वैनङ्गधराय स्वाहा याय भुवनाय स्वाहा भुवनस्य पदाय स्वाहा देवताय स्वाहा प्रजापतय स्वाहा यन्देरान्मित्राय यन्द्रजयमानः ऊर्जेत्ता विच्छयत्ता प्रजानां द्वादेवत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां मनो यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां भृष्टं यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां यश्वर यज्ञेन कल्पतां स्तोमश्चेदश्च रक्षसामादभृगच्च रतन्धरञ्च स्वर्धेवागन्मामृता भोम प्रजापाद प्रजा भोमवेत् स्वाहा समिन्धो अञ्जन्गतारं मतेनाङ्गतमग्ने मदो मत्पिन्वामानः वाजेवहन् वाजनं जातवेदो देवानां वक्षप्रयमाददत्तं युतेनाञ्जन् सम्पतो देवजानान् प्रजानन् वा जप्येददेवान् अनत्वा सप्ते प्रदिशः सचन्दाग्यस्वदामस्मै यजमानाय देहि एषश्च च वन्दश्च वाजन्नादश्च च मेऽञ्जश्च सप्ते अग्निष्ट्वा देवैर्वसुभिः सजोषा प्रेतं वह्निं वहत जातवेदाः तीर्णं बर्हिः सुष्ठरे मादशानं प्रतप्रदानं ज्योतिप्रदिशादिसन्ता आदित्यैर्नापरहते वक्षयज्ञरस्वतेरुद्रैर्नावेद लोपहूतावसुभिस्सजोषा यज्ञन्नो देवीरमतेर्दत्ता त्वष्टा वीरं देवकामं जजानत्वष्टुरर्वा जायतातुरस्वाहा त्वष्टेतं विश्वं भवानं जजानवः कर्तारमहयक्षुहोता स्वगतेरत्मन्यासमक्त उपादेवाौ हृदसप्पाथायेतो वनस्पतिर्देवलोकं प्राजानन्नक्षिणाहव्य स्वादिताने वक्षते प्रजापाते चेतं कृण्वन्ना केतवेपेशो मर्या अपेशसे समषद्भिरजा यथाः जीमोदस्येव भवति प्रदेकं यद्वर्मे यादे समधामुपस्थे अनाविद्यया तन्वादयत्वग्सत्त्ववर्माणो महिमापे पर्तो धन्वानाका धन्वाना जिञ्जाये मधन्वाना तीव्र समदो जयेम धनशत्रोरपकामं कर्णोति धन्वाना सर्वा अप्रदिश जयेम ते आचरन्ते समाने वजोषा माते वा पुत्रं वेवृतामुपस्थे अपशत्रो अन्विध्यताग्संविधाने अग्नेयजिमे विस्फुरन्ते अमित्रान् वक्षन्ते वेदागाने गन्धिकर्णं प्रियग्सखायं परिरत्वजाना योषे एव सन्ते विदतादितन्वन्ध्या यज्ञसमाने पारयन्ते
अहेरिव भोगै पर्यदिवाहं जाजाहेतिं परिबधमानः अस्तग्नो विश्वावजुनानि विद्वान् पुमान् उमा अग्रसम्परिपादविश्वताः बह्वीनां पिता भगुरस्य पुत्रस्य समानावगत्या ऋषदिः सङ्गाप्रदानात् सर्वा पृष्ठेण नद्धोदयति प्रसोदः सुपर्णं वस्ते मृगो अस्य दन्तो गोभिस्सन्नद्धा वदति प्रसोद यत्र नरस्सञ्च विचद्रवन्ति तत्रास्त्वं भ्रमिषावस्तर्मायज्ञसन्न वनस्पते वीर्यं गोहि भूयास्मत्शाखा प्रतरानस्तु वीराः गोभिस्सन्नद्धो असि वेलयस्त्वास्थातादयतजेत्वानि तते तिष्ठन्न यदि वाजनपुरो यत्र यत्र कामयाते जुषारथिः अभीषो नाम महिमानं पनायतमनः पश्चात् तनो यच्छन्तिरस्मयाः आजङ्गन्दिशान् भेषां जघनाः उपाजिघ्नते अश्वाजनिप्रजतसोऽस्वान् समच्चोदय उपश्वादय पृथिवीमतज्जां पौरुत्राते मनधां विष्टेतं जगाते यजन्तपेशजोरन्द्रेणदेवयद्धूराद्यवेय अपासेदशत्रून् यदक्रन्दप्रथमं जायमानवज्यन् सामुद्रादतवापरीषात् सेनस्य पक्षारिणस्य बाहूपस्तुत्यं महि चातन्ते अर्वन् यमेन धत्तं तृतयेन मायुनगिन्द्रायेनं प्रथमो अध्यातिष्ठते गन्धर्वोच्चरथनामागभ्याः शौरादस्वं वचवो निरादस्थ असेयमो अस्यादित्यो अर्वन्नसित्रतो हुक्येनं व्रतेन असि सोमेन तमजा विवृत्ता कुस्ते त्रीणि दिवि बन्धनानि त्रीणि आहुर्दिवि बन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उतेवामे वरो नच्छन् सर्वण्यत्राताहुः पारमं जनित्रं माते वाजन्नवमार्जनानि मासपानाग्रसनतरुणजाना अत्राते भद्रारसना पश्चिमदस्तयाभिरक्षन्ते गोपाः आत्मानन्देवनसाराजानामवो दिवा पतयन्तं पतङ्गं शिरो अपश्यं पतभिस्सुकेभिरेण विर्जयकामानं पतत्रि अत्राते रूपमुत्तममापश्यं जगेशमानमिषापते गोः यदा ते मत्तो अनभोगमानलादिगतिष्ठवोषाधिरजेगः अनत्वारथो अनुमर्यो अर्वन्ननुगावो नपगक्कनीनाम् अनुव्राता आदित्यवासक्षमे यरणो देवा मामिरे वीर्यन्ते हिरण्यशृङ्गोजो अस्य पादावनो जवा अवार इन्द्र आसीत् देवा इदस्य विरध्यामायन्यो अर्वन्तं प्रथमो अद्य तिष्ठते ईर्मान्दादित्यलेकमध्यमादत्तग्गदूरानादो दिव्यासो अद्याः अग्रसा एव श्रेणसो यादन्ते अजताक्षेषु दिव्यमज्ममस्वाः तव शरीरं पतयुष्वर्वन्तवाजित्तं वादाय भद्रजीमान् तव शृङ्गान् विच्छेदावरुद्रारण्यडजत्पुराणाचरन्ति उपप्रागाच्यसानं वाज्यर्वादेवद्रे च मनादादीद्यानः अजपुरोणे यते नापेरुच्चानो पश्चात् कवयो यन्द्रेभाः उपप्राघात् परमं यत्तदत्तमर्वाौ अच्छापितरं मातरञ्ज अद्यादेवाञ्जुष्टातमोहिगम्यातास्ते दाशुषेवार्याणि समिद्धो अद्य मनोजोदरो न देवो देवान्यादजातवेदः आचवः मित्रमगच्छकित्रान्तन्दोदकविराजप्रदेताः तनो नपात्पदरदत्तयानान्मध्वासपञ्चान् स्वादयाजक्वा मन्मान् देवरुदयज्ञमृन्दन्देवत्राजाकणुगध्वरन्नाः अरादग्गदत्तमहिमानामेष उपस्तोषामयतस्यायज्ञैः ये कदा जोदयन्ता स्वतन्त्रदेवा उभयानि हव्या आजुक्वान एढ्यो वन्दत्याजाक्यग्नेवतोभिस्सजोषाः त्वं देवानामजयक्वहोतासयेनाञ्जक्षेषितो यजीयान् प्राचीनं वर्गे प्रदिशा पृथिव्यावत्तो रत्यावृज्यते अग्रे अन्नान्
यप्रददे पितरं वरेजो देवेभ्यो अदितयस्योणं गजस्पतिर्विया विश्रायन्तां पदेभ्यो रजराजस्तम्भामानाः देवी यद्दारो बृहतेरविश्वमिन्वा देवेभ्यो उपवदतु प्राजनाः आजश्वजन्ते यजते उपाके उषादानत्ता सततान्योनौ दिव्ययोषणे बृहते दोरुक्म्याधिश्रयज्ञादिक्रपितं ददाने देव्याहोतारा प्रथमाधुवाचमिमाणा यज्ञं मनोजो यजद्धे प्रचोदयन्ता विदधेरुगारो प्राचीनं ज्योतिप्रतिशादिसन्ता आदित्यैर्नोपरादेवट्टयज्ञगरस्वते रुद्रैर्नावेद लोपावतावचभिस्तजोषा यज्ञन्नो देवीरमुदेदत्ता तुष्टा वीरं देवकामं जजानत्तोट्टरुर्वाजायदादुरत्साः तुष्टेदं विश्वं भुवानं जजानभः कर्तारमहयक्षिहोतः अश्वो गजनत्मन्यादमक्त उपादेवारदसपादायेत अनस्पतिर्देवलोकं प्राजानन्नग्निना हव्य स्वादिताने वक्षते प्रजापातेस्तपादा वा वृदानस्तद्यो जातो जादशे यज्ञमग्ने स्वाहा गतेन अभिषा पुरोगाय इदाद्य अभिराधन्तु देवाः गायत्रायत्रपतेराधं दरायाष्टागापालयिन्द्राय श्रेष्ठभाय पञ्चदशाय पार्हादाय एकादशकपालो विश्वेभ्यो देवेभ्यो जागादेभ्यः सप्तदशेभ्यो वैरूपेभ्यो साधादकपालो मित्रावरुणाभ्यामानुष्टपाभ्यामेकविग्रसाभ्यां वैराजाभ्याम् अयस्य बृहस्पताय पान्दाय प्रणवाय दाक्वराय जरुत्सावित्रौष्णे आयत्रयस्रग्गादाय दैवताय द्वादशकपालप्राजापत्यश्चररजत्यै विष्णोपत्ने जररग्नय वैश्वानराय द्वादशकपालो नो मत्या अष्टाकपालः आग्नेयकृष्णग्रे वत्सारस्वते मेषे वप्रस्थौ म्यपोष्टस्यामस्येदपृष्टो भारगस्पत्यशिल्पो वैयस्वदेवः अयन्द्रो अरुणोमारुतकल्माषै राजसग्रहीतो रामस्यामित्रो वारुणकृष्णयकाददेवात्मे स्वाहा अग्नयनेकपते रोहिताञ्जरणट्वानदो रामोषामित्रो वो राजतनाभिवैस्वदेवो विसङ्गोदो परा मारुतकल्माषाग्नेयकृष्णो दत्तारस्वते मे देवा गुणं ते स्वाहा स्याजराजोदमामरुद्राच्छब्दो मादो अग्नयपावकाः देदयस्वात्रादो भुरण्यवो वनरिषदो आयवो न सोमाः हरायो धूमकेतवो माताजूत उपद्यवि तन्तपदाघ्नयाः यजानो मित्रावरुणा यजा देवा ऋतं मृगत अग्नेयक्षिष्वन्त विक्ष्वाहि देवहूतमौ अस्वाओ अग्निरथिरेव निहोता पूर्वस्यादः द्वे विरोपेतरतस्वर्थे अन्यान्यावत्समुपादापयेते हरिरन्यस्यां भवादिस्वधावां चक्रो अन्यस्यां ददृते वर्चाः अयमिह प्रातमोधाय दातविरहोदाय जट्टो अध्वरे श्वेद्याः यमप्रावानो मृगावो वरुणचर्वणेन चित्रं विभ्रां विदेवेशे क्षीणे तदाग्रे सहस्राण्यग्निं दृग्गसुच्छादेवानवाजातपर्यन्न औक्षन् हृदयत्वेरन् भर्गरस्मादिद्योतारण्यादादयन्त मूर्जानं दिवोरथं वेदव्यावयस्वारुरमत आजातमग्निं कविग्रहं राजमते तं जनानामासन्नापात्रं जनयन्त देवाः अग्निरवृत्राणे जङ्घरद्रविणः सर्वे वन्यजाः समिन्दशुक्रागोतः विश्वोम्यं मध्वग्रजेन्द्रेण वायुना विभामित्रस्य दामाभिः आयदुषे नृपदं तेजानसुजरेदोर्नितं जौरभेग अग्निस्वर्धमनवद्यं दिवानग्रस्वाजं जनयस्वोदयच्छ अग्नेसर्धमहते सौभागाय तवज्जिम्नान्युत्तमाने दन्तो सञ्जास्पत्यग्रजयममाकर्णष्टदत्रो यथाभिदष्टमहाग्रे स्वाग्रहिमन्वरामर्करो
अग्ने इन्द्रन्नत्वा देवता वायुं प्रणन्ति राजसागतामाः स्वे अग्ने स्वाहुतप्रियासन्ततोरयाः यन्तारो ये मघवानो जनानामूर्वान्तयन्ति भगोनाम् श्रुतिश्रुतन्नवन्ने विद्देवैरग्ने दयावाभिः आसीदन्तवर्गते मित्रोर्यम प्रातर्यावानो अध्वरम् विश्वेषामते तदयज्ञयानां विश्वेषामते सर्वमानोषाणाम् अन्यर्देवानामवावृणानः सोमलेखो भावतु जातवेदाः महो अन्यस्यामि जानत्वकर्मण्यनायामिन्द्रेवरोणे स्वस्तये श्रेष्ठस्यामतविदुस्तवे मनदद्देवाना मवो अद्यावृणीमहे
परमे स्थिञ्जाता वेदस्तनो वसन् अग्नेः प्रासानया तथा नान् विलापयां विलापन्तया तथा न अतृणोजेके वेदनाः अथेतमग्नेन हविरिन्द्रश्च प्रतिहर्यतम् अग्निपूर्वाराभतां प्रेन्द्रो नदबाहुमान् ब्रवीत् सर्वो जातमानयमस्मेत्येत्यां तस्यामदे वीर्यं जातवेदप्रणो ब्रूहि यातुधानान्दचक्षः त्वया सर्वे परे दप्ता पुरस्तात्त आयन्तु प्रब्रुवाणावुभेदम् आराभस्तजातवेदोऽस्माकार्थाय जज्ञिते दूतो नो अग्ने भूत्वा यातुधानान् विलापयां त्वमग्ने यातुधानानुपाबद्धा इह वाह अथैषामिन्द्रो वज्रेणापि शेरषाणि वृश्यतु इदं हविर्यातुधानान् नदीफेणामिवाहत् य इदं स्त्रीपमानकार्यहसस्तोवताञ्जनाः अयं स्तोवान आगामदिमं स्म प्रतिहर्यत बृहस्पते पसे लब्ध्वाग्निटो भाविविध्यतं यातुधानस्य चोपपतिः प्रजान्नयस्व च निस्तोवानस्यापात परामक्षितावारं यत्र एषामग्ने जनेमानवेत्थगः आसतामत्रिणां जातवेदः तां स्तं ब्रह्माणा वावृधानो जिच्चे एषां तदरहामग्ने अस्मिन् वसुवसावोधारयन्तीन्द्रपूटावरोढो मित्रो अग्निः इममादित्या उत विश्वे च देवावत्तारस्मिन् ज्योतिष धारयन्तु अस्य देवा प्रसिज्योतिरस्तु सूर्यो अग्निरुतवाहिरण्यं सपत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोह एवम् येनेन्द्राय समभारपयां चित्तमेन ब्रह्माणा जातवेदः तेन त्वमग्नेह वर्धयेवं सा जातानां श्रेष्ठ्याधेक्येनम् ऐषां यज्ञमतवर्चो देहण्डाय स्फोटावदत्तान्यग्ने सपत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोह एवम् अयं देवानामसूरो विराजति वसाहि सत्यावरुणस्य राज्ञाः ततस्परिब्रह्माणा सादान उग्रस्य भण्डोरजमन्नाजामि नमस्ते राजन्वरुणास्तु मञ्जवे विश्वं चिग्रणिजिकेठी दृग्धं सहस्रामण्यान् प्रसोभामि साकं सुदन्सी वात शरदस्तभायं यदुभक्ताण्डोदं जिह्वया आवृजनं बहु राज्ञस्त्वा सत्यधर्मणो मुञ्चामि वरुणादहं मुञ्चामि त्वा वैश्वानरादर्णवान्महतस्परि जातानुग्रेहावादब्रह्मजापाथिकीहिनः पषट्टे पूषण्यस्मिन् सूता आवृजमाहुता कृणोतु वेदाः ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ